ॐ श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे 41 पाठः गतपाठः सम्पन्नः। अस्मिन् 41 पाठे अस्माभिः तत्र एकाच उपदेशेनुदात्तात् इति सूत्रम्, अस्य सूत्रस्य च अर्थः दृष्टः। अत्र उपदेशे यः धातुः एकाच् अनुदात्तश्च ततः परस्य वलादेः आर्धधातुकस्य इट् न स्यात्, नाम इडागमः न भवति इति सूत्रस्य अस्य अर्थः दृष्टः। तत्र उपदेशे इति यत् पदं सूत्रे वर्तते तस्य पदस्य सम्बन्धः एकाचः इत्यत्रापि वर्तते, अनुदात्तात् इत्यत्रापि वर्तते। तेन तत्र कर्तुम् इत्यस्मिन् प्रयोगे तत्र एधाञ्चकृषे इत्यस्मिन् च प्रयोगे अपि इटः निषेधः भवति। यदि उभयोः मध्ये एकत्र एव उपदेशे इत्यस्य अन्वयः स्यात् तर्हि काचित् अव्यवस्था अत्र स्यात् इति अस्माभिः गते पाठे व्याख्यायां विस्तरेण चर्चितम्। अतः तत्र उक्तम् उपदेशे इति तु उभयान्वयी भवति, नाम उभयत्रापि तस्य सम्बन्धः भवति। मध्यमणिन्यायेन अथवा तत्र देहलीदीपकन्यायेन वा। ततः अस्मिन् सूत्रे एकाचः इति कुतः उक्तम् इत्येतस्मिन् विषये तत्र विमर्शः आरब्धः। तत्र मूले उक्तं यङ्लुक् व्यावृत्तिर्यथा स्यात् इति, नाम यङ्लुकि अस्य निषेधस्य व्यावृत्तिः नाम निवृत्तिः स्यात्। तत्र एकाच उपदेशेनुदात्तात् इत्यस्य प्रवृत्तिः न स्यात्, नाम तत्र इडागमः स्यादेव। यस्मात् चर्करितम्, एवं खलु, चर्करित इत्यादिषु प्रयोगेषु इडागमः स्यादेव। तत्र एकाचः इत्यस्य तत्र नाम एकाच्त्वं तत्र धातोः न भवति। यङः विधानानन्तरं द्वित्वादिविधानं च कृत्वा तत्र अनेकाच्त्वं धातोः प्राप्तं भवति। तथापि तत्र विद्यमानः धातुरपि उपदेशावस्थायां तु एकाजेव भवति खलु, कृ इति धातुः। अतः तद्धर्मं पुरस्कृत्य, नाम तद्धातोः उपदेशावस्थापन्नं धर्मम् एकाज्रूपम् अथवा एकाच्त्वाख्यम् उपदेशापन्नं धर्मं पुरस्कृत्य यङ्लुङन्तादपि तत्र आर्धधातुकस्य बलादेः इडागमस्य निषेधः प्राप्तः भवति, सः न भवतु इति एतदर्थमत्र एकाजग्रहणं कृतं वर्तते इति
तत्र मूले उक्तं। किञ्च एतेन सहैव नाम यङ्लुक् प्रकरणे एकाज्ग्रहणेन यानि कार्याणि उक्तानि भवन्ति तानि यङ्लुगन्तप्रकरणे न भवन्ति इति उच्यते यत् तत् तेनैव सह तत्र अन्यानि अपि कानिचन कार्याणि यङ्लुकि न भवन्ति इति एतेषाम् अन्येषामपि केषाञ्चन कार्याणां तत्र परिगणनं क्रियते। अतः प्राचीनकारिका तत्र मूले एव पठिता स्मरन्तिः इति उक्त्वा तत्र अतीव प्रसिद्धा कारिका, अतीव उपयोगिनी च कारिका। स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाज्ग्रहणं चैव पञ्चैतानेन यङ्लुकि इति। एवं रीत्या एषा कारिका पठिता। अत्र पञ्चकार्याणां यङ्लुकि निषेधः उक्तः। यत्र स्थिपानिर्देशः कृतः भवति कस्यचित् कार्यस्य, यत्र शपानिर्देशः कस्यचित् कार्यस्य कृतः भवति, यत्र अनुबन्धेन कस्यचित् कार्यस्य निर्देशः कृतः भवति, यत्र च गणं निर्दिश्य किमपि कार्यम् उक्तं भवति, यत्र च एकाच् त्वम् आदाय किमपि कार्यम् उक्तं भवति, एकाच् ग्रहणेन किमपि कार्यं यत्र उक्तं भवति, तर्हि तानि इमानि पञ्चकार्याणि यङ्लुक् प्रकरणे न भवन्ति इत्युच्यते। समीचीनं। तस्मात् तत्र यङ्लुकि अस्माभिः एषा कारिका नूनमेव स्मर्तव्या भवति। तत्र कानिचन एव उदाहरणानि तत्त्वबोधिन्याम् अस्माभिः दृष्टानि। नाम यथा स्टिपा तत्र यत् कार्यं निर्दिश्यते तत् न भवति, अतः किम् उदाहरणं तत्र सिद्धं भवति इति तत् किञ्चित् विहङ्गमवीक्षणपूर्वकं, नाम अतीव अगाधतया तत्र न प्रविश्य अप्रविश्यैव किञ्चित् परिचयात्मकदृष्ट्या अस्माभिः तत्र श्रुतं। विस्तरस्तु यङ्लुक् प्रकरणे एव अस्माभिः ज्ञास्यते। तत्र एषा कारिका स्मरिष्यते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। तत्र पूर्वपक्षः अपि उपस्थापितः, पश्चात् समाधानमपि उक्तं। तद्वयं पुनः एकवारं सूक्ष्मतया विचारयामः, शृणुमः। तत्र स्मरन्तिः इति प्राचीनाचार्याः निबध्नन्ति इत्यर्थः। नाम प्राचीनैः आचार्यैः एवं काचित् कारिका निबध्यते अथवा उच्यते इति भावः। सम्यक्। ततः स्थिपा शपेत्यादेः उदाहरणानि यङ्लुक् निरूपणे स्पष्टीभविष्यन्ति इति तु अस्माभिः पूर्वं श्रुतमेव। अग्रे उक्तं नन्विह एकाज्ग्रहणात् यङ्लुकि इणनिषेधस्य व्यावृत्तावपि स्थिपादिनिर्दिष्टानां यङ्लुकि व्यावृत्तिः प्राचीनाचार्यसम्मता अपि पाणिनेः असम्मता एव इत्यतः। नाम पाणिनेः तु असम्मता एव, प्राचीनाचार्यैः सम्मता चेत् अङ्गीक्रियते, परन्तु पाणिनेः मते यङ्लुकि एतेषां इणनिषेधातिरिक्तानां चतुर्णां स्थिबादीनां कार्याणां यङ्लुकि प्रवृत्तिर्न भवति इति तत्र कथं वक्तुं शक्यते? नाम पाणिनिसम्मता सा कथं वर्तते इति चेत् तत्र उक्तम् एतच्चेति मूले उक्तम् एतच्च इहैव एकाज्ग्रहणेन ज्ञाप्यते। तदिदं प्रकृते एव एकाज्ग्रहणेन
ज्ञाप्यते इति भावः। इह नाम क्व एकाच उपदेशेऽनुदात्तात्। अतः तद्विषये अपि उक्तम्। एतत् स्तिपा शपा इति श्लोकप्रसिद्धं सर्वमपि श्लोके यत्किमपि उक्तं वर्तते, इह सूत्रे नाम अस्मिन् सूत्रे, कस्मिन् सूत्रे एकाच उपदेशेऽनुदात्तात्, एकाच ग्रहणेन एव, एकाच ग्रहणं कृत्वा एव एकदेशानुमत्या ज्ञाप्यते इत्यर्थः। नाम तत्र पञ्चानां परिगणनं यत् प्राचीनैः कृतं, तेषु नाम तस्मिन् परिगणने तत्र एकस्य देशस्य कृते अनुमतिः प्रदत्ता सूत्रकारेण, एकाच ग्रहणसामर्थ्यात्। एवं खलु? यतोहि तत्र इतः पूर्वं तत्र पठितं खलु, नाम एकाच ग्रहणं मास्तु उक्तं खलु, ननु ऊर्ध्वदन्तैः इत्यादिना परिगणितानाम् उदात्तोपदेशधातूनाम् एकाच्त्व अव्यभिचारादेव एकाच ग्रहणं मास्तु इत्युच्यते। एवं किल? तत्र सङ्कलनं कृतं वर्तते, परन्तु एकाच ग्रहणं भोः एतदर्थं नास्ति। तत्तु पाणिनिरपि जानाति। पाणिनिना यद्यपि कारिकाणां माध्यमेन परिगणनं न कृतम् इति सत्यं, वा न वा? परन्तु स्वधातुपाठे अनुदात्तान् धातून् कृत्वा सः नाम एकाचः अनुदात्तः, एकाचः ये सन्ति धातवः तान् अनुदात्तान् कृत्वा स्वयमेव सः स्पष्टीकरणं कृतवान् अस्ति यत् उपदेशे एते धातवः ये वर्तन्ते अनुदात्ताः, अनुदात्तेतधातवः ये वर्तन्ते तेषां तत्र तेभ्यः सार्वधातुकस्य इडागमः न भवति इति प्रकृते। नाम एतेन सूत्रेण एकवाक्यतया अथवा प्रकृतसूत्रसमन्वयपूर्वकं तस्य तदीयस्य धातुपाठस्य दृष्ट्वा तद् धातुपाठस्य ज्ञानं कृत्वा तद् ज्ञातं भवति। एवं किल? तर्हि तत्र तथा एकाचः इति पदस्य तत्र अतिरिक्तस्य पाठस्य कारणात् प्राचीनैः यङ्लुकि पञ्चविषयाः ये परिगणिताः न भवन्ति इति, तेषु पञ्चसु नाम तेषां पञ्चानाम् एकदेशः यः वर्तते, एकाचः व्यावृत्तिः निवृत्तिः, तस्य एकदेशस्य कृते अनुमतिं प्रदाय अन्ये अपि अत्र परिगणिताः। नाम सर्वेषामपि परिगणनं गौरवभीत्या सूत्रकारः न कृतवान्, परन्तु एकस्य एव परिगणनेन सर्वस्यापि सः सर्वेभ्यः अपि सः तत्र अनुमतिं ददाति इति भावः। एकाचः विषये तु तत्र एकाच् इत्यनेन यत्र यत्र कार्यं कृतं वर्तते तद्विषये तु अनुमतिः प्रदीयते एव, परन्तु तदनुमत्या नाम एकदेशस्य अनुमतिः कृता चेत् अन्यस्यापि सर्वस्यापि तत्र अनुमतिः भवत्येव, अन्येषामपि तत्र स्वीकारः भवत्येव। सोऽयं विषयः गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक्सुबुत्पत्तेः इत्यत्रापि चर्चितः समासेषु। एषा युक्तिः प्रतिपाद्यते तत्र नव्यैः, प्रौढमनोरमायामपि अस्ति, अपि च शेखरग्रन्थे अपि अस्ति। अतः एकदेशानुमत्या इदं ज्ञाप्यते इति तत्र उच्यते इति एतावान् विशेषः अस्माभिः गते पाठे दृष्टः। ततः
इतः अग्रे अस्माभिः अधुना पठनीयं वर्तते। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयञ्च एकचत्वारिंशः पाठः अस्माकं क्रमे सम्पन्नः अभूत्। अधुना तावत् द्विचत्वारिंशः पाठः अस्माकं क्रमे भुवादिप्रकरणस्यास्य आरब्धः भवति। कः अग्रिमः विचारः अत्र उपस्थाप्यमानः वर्तते, एतस्मिन् विषये इदानीम् अग्रे वयं पठामः। अग्रे उच्यते ननु हनोवधलिङि लुङि च इति हनधातोः वधादेशे। एवं खलु? तत्र पश्यन्तु, हनोवधलिङि इति उच्यते। नाम लिङि परतः हन् इति धातोः स्थाने वध इति आदेशः भवति। एवं खलु? लुङि च नाम लुङि अपि तथा भवति। लुङि परतः अपि हन् इति धातोः स्थाने वध इति आदेशः भवति। कथयति हनधातोः वधादेशे कृते अवधीत् इत्यत्र इडागमः न स्यात्। एवं खलु? अवधीत् इति वर्तते, तत्र इडागमः भवति। तत्र हन् धातुः लुङ् इति लकारः भवति। ततश्च विकरणप्रत्ययः च्लि इति आयाति। तस्य च्लेः स्थाने सिच् इति भवति। वस्तुतः लुङः स्थाने आदौ तिबादेशः कर्तव्यः, लुङ् तिप् इति भवति। चिलि इति विकरणप्रत्ययः, यद्यपि तत्र वस्तुतः लुङावस्थायामेव वध इति आदेशः कर्तव्यः। हन् लुङ्। हन् तु नकारान्तः धातुः एकाच्, तस्य स्थाने लुङि परतः लुङि च इत्यनेन वध इति आदेशः भवति। वध इति योऽयमादेशः सः तु अनेकाच्त्वं भजते। सम्यक्। वध तिप् वधति इति स्थितौ च्लि इति विकरणप्रत्ययः भवति। यतोहि लुङ्लकारः एषः, च्लेः सिच् प्रत्ययः भवति। तत्र वध सिच् तिप्। तदनन्तरं वध सिच् तिप् इत्यवस्थायाम् इतश्च इत्यनेन इकारलोपः भवति। वध सिच् त्। तदनन्तरम् अस्ति सिचो वृक्तेः इति एकं सूत्रं, तेन सूत्रेण अपृक्तस्य त् इत्यस्य ईडागमः भवति। ईट् इति। वध सिच् ईत्। सम्यक्। तदनन्तरं तत्र नाम प्रकृते अडागमः भवति। लुङ् लङ् लृङ् शब्दार्थः अवध स ई त्। सम्यक्। तदनन्तरम् आर्धधातुकस्य इडबलादेः इत्यनेन सिचः इडागमः भवति। अवध इ स ई त्। सम्यक्। ततः तत्र अतोलोपः इत्यनेन धकारोत्तरवर्तिनः अकारस्य लोपः भवति। अवध इ स ई त। सम्यक्। तदनन्तरम् इट् ईटि अचिरेण अस्माभिः सूत्रं पठिष्यते। इट् ईटि इत्यनेन सूत्रेण तत्र ईडागमः यः प्राप्यमाणः भवति तस्य लुक् भवति। एवं किल? इदं यत् सूत्रं वर्तते इट् ईटि, तत्तु सूत्रम् एतावता अस्माभिः न पठितम्। एवं किल? अस्ति सिचो वृक्ते अग्रे पठिष्यते। तर्हि तेन सूत्रेण ईडा तत्र यः सिच् वर्तते तस्य सिचः लुक् भवति। सम्यक्। कस्याम् अवस्थायाम्? अवध इ स ईत। एवं खलु? इटः परतः ईट् यः भवति तस्य लुक् भवति। तर्हि किम् अवशिष्यते? अवध इ ईत। ह्रस्वः यः इकारः, दीर्घश्च यः ईकारः, तयोः द्वयोः अपि सवर्णदीर्घः तत्र भवति। एवं खलु? अतः अवध ईत मेलनेन अवधीत् इति रूपं तत्र सिद्धं भवति।
सम्यक्। एषा रूपसिद्धिः अत्र सोपानशः नूनमेव ज्ञातव्या भवति, अन्यथा तत्र प्रकृते यः सिद्धान्तः उच्यमानः वर्तते तस्य अवगमने क्लेशः भवति। अस्तु, इदानीं पश्यन्तु अत्र ननु हनोवधलिङि लुङि च, हनोवधलिङि इति अनुवृत्तिं ज्ञापनाय तथा उक्तवान्, यद्यपि लुङि च इत्यस्य एव अत्र विषयः वर्तते। कथयति लुङि च इति हनधातोः वधादेशे कृते अवधीत् इत्यत्र इडागमः न स्यात्। अवधीत् इत्यत्र इडागमः न भवति इति। एवं खलु, कुतः न इडागमः केन? आर्धधातुकस्य डबलादेः इत्यनेन खलु। कस्य? सिचः वा न वा? इडागमः च अपेक्षितः अवधीत् इति रूपं यदि साधनीयम्, अन्यथा सिचः इटः परतः सिचः अलाभात् इति च परे लुक् न भवेत् ईटि इत्यनेन। इटः परतः स तादृशः सिचैव लुप्यते यदा तस्मात् परतः ईट् इति भवति। एवं किल। तर्हि तत्र प्रकृते उच्यते नाम इडागमः एव न स्यात्। कुतः न स्यात्? वधादेशे कृते, वधादेशं यदा कुर्मः, अनेकाच्त्वे अपि, नाम अनेकाच्त्वं वर्तते कस्य? वध इति आदेशस्य। तत्र धकारात् परतः विद्यमानः अकारः यस्य अतोलोपः इत्यनेन लोपः कृतः, सः इति संज्ञकः नास्ति, सः तु आदेशस्य एव अवयवभूतः वर्तते, सः अनेकाच् अस्ति। एवं किल। उक्तं वधादेशे कृते अनेकाच्त्वे अपि धातूपदेशे हन्तेः एकाच्त्वात्। धातुः मूलतः कः वर्तते? हन् वर्तते। धातुः वध इति नास्ति, धातुः हन् अस्ति। एवं खलु। धातुपदेशे हन्तेः एकाच्त्वात्, नाम हन् धातुः तत्र एकाच् वर्तते। एवं किल। अतः आदेशः अनेकात् स्यात् नाम, परन्तु यस्य स्थाने अयम् आदेशः जातः वर्तते सः यः धातुः हन् इति, सः तु धातुः तत्र एकाजेव किल वर्तते, वा न वा? सः धातुस्तु एकाजेव वर्तते। अतः तत्र एकाच उपदेशेऽनुदात्तात् इत्यस्य निषेधः प्रवर्तेत। तस्य अयं निषेधः यदि प्रवर्तेत तर्हि सिचः आर्धधातुकस्य इडागमः आर्धधातुकस्य डबलादेः इत्यनेन न स्यात्। यदि इडागमः न स्यात् तर्हि सिचः अपि लुक् न स्यात् इट् ईटि इत्यनेन। अवधीत् इति इष्टं रूपं न लभ्येत। अतः प्रकृते इडागमः अपेक्षित एव, इडागमस्य निषेधः नापेक्षितः। इडागमस्य च निषेधः प्रकृते यः मूलतः धातुः वर्तते हन् इति धातुः, सोऽयं धातुः एकाच् वर्तते। एकाच्त्वात् प्रकृते एकाच् उपदेशेऽनुदात्तात्, अनुदात्तोऽपि वर्तते, एकाच् उपदेशेऽनुदात्तात् इति सूत्रानुसारेण प्रकृते इडागमः न स्यात्। एवं खलु। अतः तत्र अनिष्टं रूपं स्यात्। न च वधः इति धातुः वर्तते। एवं किल। सः तु आदेशः वर्तते हन् इत्यस्य स्थाने। यदि वधः इति एव धातुः स्यात् तर्हि तु चिन्ता एव न भवति स्म। तर्हि तु एकाच उपदेशेऽनुदात्तात् इत्यस्य अत्र प्रवृत्तिरेव न भवति स्म। कुतः? वधः इत्येतस्य अनेकाच्त्वात्। एवं किल। अतः अतः कथयति। किं कथयति? नाम समाधानमुच्यते।
अत्र समस्या या वर्तते अथवा पूर्वपक्षः यः उपस्थापितः सः सुष्ठु अस्माभिः अवधारणीयः। ततः परमेव प्रकृते समाधानस्यापि स्पष्टता भवेत्। एवं किल? तत्र कथयति अच इत्येवैकत्वेत्यादि व्यावर्त्यते इत्यन्तम्। नाम तत्र मूले या पङ्क्तिः उक्ता समाधानत्वेन अचः इत्येवैकत्वविवक्षया इत्यतः आरभ्य तत्र एकग्रहणसामर्थ्यात् अनेकाच्कोपदेशः व्यावर्त्यते। एतावती या पङ्क्तिः पठिता तस्यां पङ्क्तौ समाधानं वर्तते। आदौ सा पङ्क्तिः सामान्येन पठनीया। ततः व्याख्याता कथं तान् पङ्क्तिं व्याचक्षाणः, अर्थात् कथं तस्याः पङ्क्तेः व्याख्यानं कुर्वन् वर्तते इति चापि तत्र अस्माभिः द्रष्टव्यम्। समीचीनम्। तत्र कथयति, मूले पश्यामः। सामान्येन सरलार्थञ्च आदौ पश्यामः। अचः इत्येव एकत्वविवक्षया तद्वतः ग्रहणेन च सिद्धे। नाम अचः इति एकाचः इति अनुक्त्वा अच उपदेशेनोदात्तात् इत्येव खलु वक्तुं शक्यते। का वा समस्या अस्ति वा न वा? अचः इति एकत्वविवक्षया, नाम एकत्वस्य विवक्षया एव, नाम अचः इति एकवचनं पठति चेदपि अचः इति एकवचनपठनेन एव एकत्वस्य विवक्षा तत्र पूर्तिं गच्छति स्म खलु, वा न वा? अचः इति षष्ठ्यन्तमेकं पठित्वा एकवचनग्रहणेन एकस्य एव अचः एकस्मिन् काले ग्रहणं भवितुमर्हति स्म खलु। एकग्रहणं कुतः? पुनः एकग्रहणं विधाय एकः अच यस्य इति कुतः? अचः इत्यनेन एव एकत्वस्य, नाम एकाचः तत्र विवक्षा पूर्तिं गच्छति स्म खलु। कथयति इति एकत्वविवक्षया तद्वतः ग्रहणेन च सिद्धे। नाम एकाज्वान् यः वर्तते, एकाज्युक्तः यः वर्तते तस्य च ग्रहणेन, नाम अचः इति एकवचनेन एक अज्युक्तः यः धातुः तादृशस्य धातोः ग्रहणेन च सिद्धे। एवं खलु? तस्य ग्रहणं भवति स्म खलु एकवचनेन। अतः किमर्थं तत्र एक इति ग्रहणं कृतं तदेव कथयति। एकग्रहणसामर्थ्यात्, नाम तथापि एकग्रहणं सूत्रकारेण कृतं, तत्सामर्थ्यात् अनेकाच्कोपदेशः व्यावर्त्यते इति। नाम अनेकाच्कः यः उपदेशः वर्तते तस्य व्यावृत्तिः भवति। व्यावृत्तिः नाम निवृत्तिः भवति। एवं किल? नाम अनेकाच्कः यः उपदेशः वर्तते तत्र एकाच उपदेशेनोदात्तात् इति नियमः नोपतिष्ठते। सः एकाचः धातोः स्थाने वा उपदेशः आगतः स्यात्। यथा हन् इति एकाच धातुः नकारान्तः, अस्य स्थाने वधः इति आदेशः अनेकाच् जातः वर्तते, तद्वत्। नाम अभिप्रायः एषः, धातुः मूलतः धातुः एकाच्, परन्तु तस्य उपदेशः तु तस्य स्थाने विहितः आदेशस्तु अनेकाच्। यदि तर्हि तत्र तादृशधातोः सन्दर्भे, नाम तादृशधातोः तादृशादेशसन्दर्भे तत्र एकाच उपदेशेनोदात्तात् इति निषेधः न प्रवर्तते, नाम इडागमः भवत्येव इति। नाम एकाच्कः उपदेशः यः वर्तते तत्र अस्य नियमस्य व्यावृत्तिः भवति एकग्रहणसामर्थ्यात्। अन्यथा अचः इत्यनेन एव
ज्वतः धातोः लाभः नाम अत्र अर्थलाभः भवति स्म एव। तथापि एकग्रहणम् एतं नियमम् अत्र ज्ञापयति। एकग्रहणं व्यर्थः सत् एतं नियमं ज्ञापयति यत् प्रकृते धातुः यदि मूलावस्थायाम् एकाच् तस्य स्थाने विहितः आदेशः अनेकाच् तर्हि तादृश अनेकाजादेशपक्षे अथवा तादृश अनेकाजादेशप्रसङ्गे इणनिषेधः न प्रवर्तते, अपि तु इडागमः भवत्येव इति। सम्यक्। अतः तत्र इडागमः भवत्येव, अवधीत् इत्यादि निरूपाणि सिद्ध्यन्त्येव इति भावः। व्याख्याता अधुना एतत् कथं व्याख्याति तदपि पश्यामः। समीचीनं। कथयति एकाच् उपदेशेनुदात्तात् इत्यत्र एकग्रहणम् अपनीय अचः इत्युक्ते अपि एकाच् इति लभ्यते। तत्र अचः इति एतावदेव यदि कथयामः तर्हि अपि एकाच् इत्यस्य ग्रहणं भवत्येव। कथयति एकवचनोपात्तस्य एकत्वस्य त्यागे प्रमाणाभावात्। नाम एकवचनेन गृहीतस्य एकत्वं त्याज्यं बहुत्वं ग्राह्यम् इति एतादृशे व्याख्याने प्रमाणं यत्किमपि नास्ति, प्रमाणाभावः तत्र वर्तते इति भावः। एवं खलु। अग्रे कथयति न चैवं सति एकत्वविशिष्टात् अचः परस्य इत्येव लभ्येत। नाम एवं रीत्या तत्र एकत्वविशिष्टात् अचः परस्य नाम एकत्वसहितः यः अच् वर्तते, नाम एक अज्रूपः एकस्वररूपः यः वर्तते धातुः, तस्मात् परस्य एव वलादेः आर्धधातुकस्य इडागमः न भवति इति एतावान् एव अर्थः लभ्येत। न तु एकाच्कात् इति बहुव्रीह्यर्थः इति वाच्यं। नाम एकाच्कात् धातोः परतः विद्यमानस्य आर्धधातुकस्य इडागमः न भवति इति बहुव्रीह्यर्थः बहुव्रीह्यापन्नः अर्थः न लभ्येत इति न वाच्यम्। एवं खलु। कुतः न वाच्यं? तत्र युक्तिः प्रदर्श्यते। कथयति अनुदात्तोपदेशपरिगणने अनुदात्तोपदेशकाः ये सन्ति धातवः तेषां परिगणने शक्ल पचिं मुच्यादीनां तत्र अनुदात्तोपदेशतया शक्ल इति धातुः नाम शक् इति अवशिष्यते तस्य, पचि इति धातुः पच् इति अवशिष्यते तस्य, मुच् इति धातुः इत्यादीनां परिगणनसामर्थ्येन नाम तत्र एते परिगणिताः। अचः इत्यस्य नाम अचः इति यत् पदं तत्र पठितं नाम यदि क्रियेत क्व एकाचोपदेशनुदात्तात् इत्यत्र अचः इत्यस्य मत्वर्थलक्षणाम् आश्रित्य नाम तत्र मत्वर्थः यः वर्तते सः लक्षणया तत्र स्वीक्रियते। एकाजवतो ग्रहणसम्भवात् नाम एकाचवतः तत्र ग्रहणं भवत्येव। नाम तत्र सूत्रकारेण स्वयं एकाच धातवः यः वर्तन्ते ते अनुदात्ताः पठिताः वर्तन्ते तत्र ते किं निमित्ताः? एतेभ्यः परतः बलादेः आर्धधातुकस्य इडागमः न स्यात् इति एतदर्थं खलु, वा न वा? तर्हि तादृशव्यवहारेण एव विज्ञाय प्रकृते अचः इति वदति चेदपि तादृश नाम एकाचाम् अनुदात्तत्वधर्मं पुरस्कृत्य सद्यः अत्र अचः इति
एतावदेव वचनं पठति चेदपि तत्र मत्वर्थः लक्षणया उद्भासितः भवति, ज्ञातः भवति इति। नाम एकः अच् यस्य धातोः तादृशात् परस्य वलादेः आर्धधातुकस्य इडागमः न भवति इति तेनैव ज्ञातं भवति इति भावः। एवं किल? अतः बहुव्रीह्यर्थः अत्र न लभ्यते इति न भवता शङ्कनीयम्। अतः प्रकृते एकग्रहणं सर्वात्मना व्यर्थमेव, व्यर्थं सत् अपि तत्र पठितं। किमर्थं पठितम् इति चेत् सूत्रकारेण नूनमेव तत्र किमपि भिन्नं किञ्चित् अधिकं विवक्षितं वर्तते। किं तद् अधिकं विवक्षितम् अस्ति इति चेत् तत्र इदमेव अधिकं विवक्षितं सूत्रकारस्य। धातुः एकाच् अस्ति, तस्य स्थाने विहितः आदेशः अनेकाच् अस्ति चेदपि तादृश अनेकाच् धात्वादेशप्रसङ्गे सति वदः इत्यादौ तत्र एकाच उपदेशेनुदात्तात् इति निषेधः न प्रवर्तेत, परन्तु इडागमः भवेदेव इति। यदि तु धातुः अपि एकाच्, तस्य स्थाने विहितः आदेशोऽपि एकाच्, तदा तु इणनिषेधप्रसङ्गः भविष्यत्येव, यदि सः धातुः उपदेशावस्थायाम् अनुदात्तोऽपि तर्हि। तादृशं किमपि स्थलं स्याद् वा न वा इति तु वयम् अनुपदम् अग्रे एव विस्तरेण ज्ञातुं शक्ष्यामः। अस्ति वा न वा इति सद्यः अहमपि न स्मरामि, न च एतावता जानामि। जानीयां चेदपि न स्मरन्नस्मि। अग्रे तादृशः सन्दर्भः आगमिष्यति यदि द्रक्ष्यामः। सम्यक्। ततः उच्यते अग्रे, तदेवम् अचः इत्यनेन एव, नाम अचः इति एव यदि पदं करोति, एकग्रहणं न करोति, कथयति एकाच् कात् इति सिद्धे, नाम अयम् अर्थः तत्र लब्धः एव भवति, एकाच् कात् इति। यदेकग्रहणं करोति, नाम एकग्रहणं यत् तत्र क्रियते, तत्सामर्थ्यात्, नाम तत्सामर्थ्यादेव उपदेशे सर्वत्र एकाचेव, नाम उपदेशावस्थायां तु सर्वत्र एकाचेव, न तु कस्मिंश्चिद् अपि उपदेशे अनेकाच् इति अर्थकल्पनया। कदाचित् अनेकाच् कोपदेशधातुर्व्यावर्त्यते इत्यर्थः इति। एवं खलु? नाम अनेकाच् कोपदेशधातुः यः वर्तते तस्य व्यावृत्तिः भवति। सः अत्र तस्य व्यावर्तनं क्रियते, सः अत्र इण्निषेधकोटौ न प्रविशति वा न वा इत्यस्ति। परन्तु अपेक्षितमस्ति यत् तत्र वधादेशः जातः स्यात्। एवं खलु? इत्यस्ति। एकवारं पुनः एतां पङ्क्तिं पठामः। तदेवम् अचः इत्यनेन एव एकाच् कात् इति सिद्धे यदेकग्रहणं करोति तत्सामर्थ्यात् सर्वत्र एकाच् एव, न तु कस्मिंश्चिद् अपि उपदेशे अनेकाच् इति अर्थकल्पनया, कस्मिंश्चिदपि उपदेशे अनेकाच् त्वं तस्य स्यात् इति एतादृश अर्थः तत्र न ग्राह्यः। तत्र न तु इति उक्तं खलु, न तु कस्मिंश्चित् अपि उपदेशे, यतोहि वधः इति आदेशत्वेन यः पठितः सोऽपि एकः उपदेशः एव अस्ति खलु। एवं खलु? अनेकाच् इति अर्थकल्पनया कदाचित् अनेकाच् कोपदेशधातुर्व्यावर्त्यते, नाम कदाचित् कस्मिंश्चित् प्रसङ्गे अथवा प्रयोगे सति अनेकाच् धातुः व्यावर्त्यते। अनेकाच् धातुना अनेकाच् कोपदेशधातुः व्यावर्त्यते इति भावः।
हन् धातुः अनेकाच्कोपदेशः वर्तते, नाम अस्य स्थाने यः उपदेशः क्रियते सः, अस्य स्थाने यः आदेशः क्रियते सः आदेशः अनेकाच् वर्तते। एवं खलु? अतः तस्य अनेकाच्त्वात् तादृशसन्दर्भे अनेकाच्कोपदेशधातुः यः वर्तते, यतः हन् स्थाने वध इति आदेशः यः विहितः सोऽपि उपदेशभूतः एव, परन्तु सः अनेकाच् वर्तते, तदेव खलु? न तु कस्मिंश्चित् अपि उपदेशे अनेकाच् इत्यर्थकल्पनया। कदाचित् अनेकाच्कोपदेशधातुर्व्यावर्त्यते, अनेकाच्कोपदेशधातुः यः वर्तते तस्य व्यावृत्तिः क्रियते। अनेकाच्कोपदेश इत्युच्यते, अनेकाचकादेश इति नोच्यते अत्र। नाम यदि हन् धातोः स्थाने वध इति आदेशः क्रियते तथापि स्थानिवद्भावेन हन् इत्यत्र विद्यमानः धातुधर्मः सः वध इत्यत्रापि अस्ति एव खलु। अतः तादृशवध इति आदेशे जाते सत्यपि तत्र सः मूलतः धातुः यदि एकाच् वर्तते चेदपि तत्र यः हन् इति धातोः एकाच् धर्मं पुरस्कृत्य इणनिषेधः प्राप्यमाणः आसीत्, सः न प्रवर्तते इति भावः। एवं खलु? तेन किं नाम एतावता किम् आयातम्? एतावता तदेव आयातं वयं जानीमः, अवधीत् इति अस्माभिः साधितं। कथयति? तेनेति मूले पश्यन्तु। तेन वधेः हन्त्युपदेशे एकाचोऽपि न निषेधः इति। इति खलु तत्र उच्यते। व्याख्याता कथयति, उपदेशे सर्वत्र एकाच् इत्येव अर्थलाभेन हन्त्युपदेशे, हनिति स्थान्युपदेशे एकाचोऽपि सतः हन् इति धातोः आदेशस्य वधेः परस्य, वध इति आदेशः स्थिपानिर्दिष्टः वर्तते, वधेः परस्य इणनिषेधः न इत्यर्थः। तत्र वाक्ये वधेः परस्य इति अध्याहार्यं, तत्र वधेः इति पञ्चमी अस्ति। मूले पश्यन्तु, पुनः वाक्ये अध्याहृत्य पठामि। अन्वयसौकर्यदृशा अपेक्षितानां पदानाम् अत्र अन्तर्भावं कृत्वा पठामि। तेन वधेः परस्य, एवं खलु, इणनिषेधः न, नाम हन्त्युपदेशे एकाचः न निषेधः इति। हन्त्युपदेशभूतः यः वध इति वर्तते, हन्त्युपदेशे एकाचः न निषेधः, नाम एकाच् हन् इति धातुः तु मूलतः तत्र एकाच वर्तते, वा न वा? तस्य स्थाने यः आदेशः विहितः सः अनेकाच वर्तते, वधः इति। तद् स्पष्टतया व्याख्याता अपि कथयन्नस्ति। उपदेशे सर्वत्र एकाच् इति एकाच् एव अर्थलाभेन हन्त्युपदेशे, नाम हनिति स्थान्युपदेशे एकाचोऽपि सतः, नाम स्थानी भूतः सः हन् इति धातुः यः वर्तते सः एकाच् वर्तते। हनिति धातोः आदेशस्य, नाम हन् इति धातोः स्थाने यः आदेशः क्रियते कः? वधः इति। वधेः परस्य इणनिषेधः न, नाम वधेः परतः विद्यमानस्य इणनिषेधः न प्रवर्तते। कुतः? तदेव कथयति, कुत इत्यतः एक आदेशोपदेश इति। मूले पश्यन्तु, आदेशोपदेशे अनेकाच्कत्वात्, नाम
आदेशभूतः यः उपदेशः वर्तते कः वध इति, सः तु अनेकाच्त्वं भजते, तस्य अनेकाच्त्वं वर्तते। एवं खलु? आदेशोपदेशे अनेकाच्कत्वात् कथयति अग्रे अवधीत् इत्यादौ अतो हलादेर्लघोः इति वृद्धिनिवृत्तये हनो वधादेशस्य अदन्ततायाः भाष्ये उक्तत्वात् इति भावः। नाम तत्र अवधीत् इत्यत्र वदव्रजहलन्तस्याचः इत्यनेन वृद्धिः प्राप्ता भवति। वृद्धिः यदि स्यात् तर्हि अवाधीत् इति रूपं स्यात्। वदधातोः अवादीत् यथा भवति तथा। परन्तु तत्र अतो हलादेर्लघोः इति इत्यनेन तत्र वृद्धेः निवृत्तिः उच्यते। अतः वृद्धिनिवृत्तये हनो वधादेशस्य अदन्तत्वम् उच्यते। कदाचित् प्रश्नः स्यात् बुद्धौ भवताम् अथवा अस्माकं पठनसमये प्रश्नः अपि उत्पद्येत, कः भोः वधः इति आदेशः अनेकाच्त्वेन कुतः उपदेष्टव्यः, धकारात् परतः तत्र अकारः किमर्थं पठनीयः, एवं खलु इति कदाचित् अस्माकं बुद्धौ प्रवर्तेत। परन्तु तथा न, तस्य प्रयोजनमस्ति। अतो हलादेर्लघोः इत्यस्य सूत्रस्य प्रवृत्त्यर्थम् अस्य अकारान्तत्वम् अपेक्षितं वधः इति आदेशस्य। सः भिन्नः विषयः यत् अवधीत् इत्यादीनां रूपाणां साधनाय तत्र अतोलोपः इत्यनेन अकारस्य लोपमेव वयं कुर्मः, सः भिन्नः विषयः। परन्तु प्रकृते तत्र अतो हलादेर्लघोः इत्यादीनि सूत्राणि यथा प्रवर्तेरन् तदर्थम् अत्र अस्य अदन्तत्वेन पाठः क्रियते इति भावः। सः चायं विषयः भाष्येपि उक्तः वर्तते। हनो वधादेशस्य अदन्ततायाः भाष्ये उक्तत्वात् इति भावः। सम्यक्। इति कश्चन विशिष्टः विचारः एकाच उपदेशेनुदात्तात् इत्यत्र सम्पन्नः भवति। वस्तुतः वयं तु को स्मः, वयं समः एधाञ्चकृषे अथवा एधाञ्चकृसे इत्यत्र स्मः। तत्र आर्धधातुकसेडवलादेः इत्यनेन सूत्रेण इडागमः प्राप्तः। तस्य इडागमस्य निषेधाय इदं सर्वं प्रपञ्चनम् अस्माभिः अत्र श्रुतम्। यद्यपि प्रपञ्चनम् अत्र विस्तरेण श्रुतम्, अग्रे अस्य प्रयोजनानि स्फुटानि भविष्यन्ति। अतः यावत् शक्यमत्र वारद्वयं वा वारत्रयं वा पुनः पुनः वा पठित्वा अत्रत्याः विषयाः बुद्धौ स्थापनीयाः, यत्नः विधेयः। तथापि काचित् न्यूनता अवगमने यदि स्यात् तर्हि अनुपदमेव सा स्पष्टी भविष्यति। सम्यक्। धैर्यं तु न त्याज्यम्। अस्तु। तर्हि कृधातुः अनुदात्तः तत्र उपदेशे एकाच् च, एवं किल? यतोहि तत्र उक्तम् उपदेशे यो धातुः एकाच् अनुदात्तश्च, एवं खलु? एकाजपि अपेक्षितः अनुदात्तोऽपि अपेक्षितः। अतः कृ इत्यत्र एकः अजपि वर्तते, तत्र विद्यमानः ऋ इति वर्णः यः वर्तते सः अनुदात्तोऽपि वर्तते। सम्यक्। अतः एधाञ्च कृ से इत्यत्र तत्र इडागमः न भवति इति वक्ष्यते। परन्तु ततः पूर्वं केचन विषयाः उच्यमानाः सन्ति। व्याख्यात्र जिज्ञासा अत्र उत्पाद्यमाना वर्तते। किं कथयति? ननु केते अनुदात्ताः धातवः, केते अनुदात्ताः धातवः इत्यत आह। नाम वयं कथं जानीमः? अयं धातुः अनुदात्तः वर्तते, डुक्रिय इत्यत्र कृ इति अवशिष्यते, यस्य च अनुप्रयोगः अस्माभिः एधाञ्चक्र इत्यादिषु कृतः वर्तते। प्रकृतेऽपि तस्य एव धातुः स्वीकृतः वर्तते अनुप्रयोगाय। तत्र कृ इति यः धातुः वर्तते सः धातुः
अनुदात्तः वर्तते इति वयं कथं जानीमः? वा न वा? उदात्तचिह्नं किमपि यदि दृश्यते धातुपाठे तदा तु अस्तु ज्ञातुं शक्यते, परन्तु स्वरचिह्नानि तु अधुना न लक्ष्यन्ते किल? वा न वा? अतः तत्र नाम कथं ज्ञातुं शक्यते? उपद्विसहस्रं धातवः सन्ति अखिलेऽपि धातुपाठे। तेषां धातूनां विषये कथं वा ज्ञातुं शक्यं यत् अमुकः धातुः एकात् सन् उदात्तः वर्तते, अयम् अनुदात्तः च वर्तते। तदेव अत्र पृष्टं, ननु के ते अनुदात्ताः धातवः इत्यतः आह। नाम अतः कथयति, किं कथयति? अनुदात्तास्त्वनुपदमेव इति मूले पश्यन्तु। अनुदात्तास्त्वनुपदमेव सङ्गृहीष्यन्ते। नाम अनुदात्ताः सन्ति ये धातवः समग्रे अपि धातुपाठे ये धातवः अनुदात्ताः वर्तन्ते तेषां तु सङ्कलनं वयम् अचिरेण अग्रे करिष्यामः एव इति भावः। एवं खलु? तत् अनुपदं नाम कोऽर्थः कथयति? पदस्य पश्चात् अनुपदम् अव्ययीभावसमासः भवति, अस्माभिः पूर्वं पठितं वर्तते। पदमात्रे अतीते सतीत्यर्थः, अनन्तरम् एव इति यावत्। अनुपदम् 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 इति असकृदुच्यते खलु मयापि। तस्य कः अर्थः? अनन्तरं, नाम अनन्तरं वक्ष्यते, अनुपदमेव वक्ष्यामः इति। नाम पदमात्रे अतीते नाम ततः पूर्वं कानिचन पदानि पठनीयानि, तेषां स्पष्टीकरणानन्तरम् अग्रे आगमिष्यति, अनन्तरम् अचिरेण एव आगमिष्यति, तदा पठिष्यामः, तदा ज्ञास्यते। तदर्थं मया गतपाठे भवतां कृते एकः परामर्शः अपि दत्तः। ऊदृदन्तैः इत्यादि इणशिद्धम् इत्यादि सूत्रे अग्रे मया ह्यः इङ्गितं कृतमासीत्। ऊदृदन्तैः इत्यादयः पञ्चशाः कारिकाः पठिताः वर्तन्ते। ताः कारिकाः एकस्मिन् पुटे विलिख्य एकत्र फलके स्थापयन्ति चेत् नूनमेव तत्र अस्माकं प्रयोजनाय तद्भवति। वयम् अनुक्षणं निर्णेतुं शक्नुमः, आम् अयं धातुः अनुदात्तः वर्तते, अतः अस्मात् बलादेः आर्धधातुकस्य इडागमः कर्तव्यः वा न वा इति अस्माकं विवेकः तत्र जायते। सम्यक्। ततः तत्र अग्रे कथयति, एदहाञ्चकृषे इति। इदानीं रूपसिद्धिः अत्र आगत्य उच्यते। कथयति, इडभावे नाम इडागमस्तु न भवति, एदहाञ्चकृसे प्रत्ययावयवत्वात् षत्वं। थास् अस्ति, थासस्य नाम थास् इत्यस्य स्थाने से इति आदेशः अस्माभिः कृतः। अयं प्रत्ययः एव, अतः प्रत्ययावयवत्वात् प्रकृते से इत्यस्य यः सकारः तस्य स्थाने षकारः भवति, षकारादेशो भवति इति भावः। अतः एधाञ्चकृषे इति रूपं तत्र सिद्धं भवति। सम्यक्। तर्हि मध्यमपुरुषस्य एकवचनस्यापि अस्माभिः सिद्धिः अत्र कृता। अपि च वयं क्व स्मः तद् आरम्भात् सर्वं बुद्धौ स्थापनीयम्। एधधातोः विषये पठन्तः स्मः, तस्य लट्लकारः सम्पन्नः, लिटि काचित् विशिष्टा व्यवस्था वर्तते। बहवः सिद्धान्ताः अत्र पठिताः वर्तन्ते, येषाम् अग्रिमेषु प्रकरणेषु अपि उपयोगः भविष्यति। अतः तान् लिटस्सम्बन्धिनः सिद्धान्तान् वयं पठन्तः स्मः। तत्र मध्यमपुरुषस्य एकवचनं यावत् एतावता सिद्धिः सम्पन्ना वर्तते क्रियापदानां। समीचीनम्। अग्रे उच्यते, एधाञ्चक्राथे इति। एवं किल? कथयति, लिट आधामादेशः टेरे त्वम् इति। नाम
मध्यमपुरुषः वर्तते एधान् कृ एतस्मात् लिट् यः भवति तस्य स्थाने आथाम् इति आदेशः एधां कृ आथां टेरेत्वम् एधां कृ आथे यतोहि टिभागः कः आम् तस्य स्थाने एत्वम् अतः आथे इति लभ्यते एधां कृ आथे द्वित्वादिपूर्ववत् एवं खलु कृ आथे कर्कृ आथे ककृ आथे चकृ आथे एधां चक्र आथे एवं खलु कथयति आम् सिद्धम् एधां चक्र आथे इत्यवस्थायाम् एधां चक्राथे इति खलु रूपं साधनीयम् अतः एधां चक्र इत्यत्र यः ऋवर्णः वर्तते सः यणं प्राप्नोति रेफः आगच्छति एधां चक्र आथे एधां चक्राथे इति रूपं तत्र सिद्धं भवति सम्यक् ततः अग्रे कथ्यते लिटः ध्वमष्टेरे त्वे नाम बहुवचने उच्यते अधुना नाम एधां कृ लिट् मध्यमपुरुषस्य द्विवचने क्षन्तव्ये बहुवचने ध्वं प्रत्ययः टेरे त्वे नाम ध्वम् इत्यत्र टिभागः कः अम् तस्य एत्वं का स्थितिः जाता एधां कृ ध्व एधां कृध्वे इति खलु लब्धं द्वित्वादौ कृकृध्वे कर्कृध्वे ककृध्वे कुहोश्चुः चकृध्वे एधां चकृध्वे इति स्थितिः तदेव कथयति एधां चकृध्वे इति स्थिते नाम इत्यवस्थायां यद्यपि एधां चकृध्वे इतः अग्रे अत्र धकारस्य धकारादेशविधानम् एव अवशिष्यते अन्यत्तु कार्यं सिद्धप्रायं समीचीनं तदर्थम् अग्रे अत्र सूत्रम् अस्ति आरभ्यमाणं सूत्रं पठनीयम् अस्ति सूत्रं च वर्तते एवम् इणश्शीध्वं लुङ्लिका क्षन्तव्यः इणश्शीध्वं लुङ्लिटां धोङ्गात् इत्यस्ति तत्र इणः इति पञ्चम्यन्तं पदं भवति पञ्चम्यन्तं वा षष्ठ्यन्तं वा पञ्चम्यन्तमेव इणः इति पञ्चम्यन्तं शीध्वं लुङ्लिटाम् इति व्याख्याता स्वयमेव अस्य विषये अस्य विग्रहविषये कथयन् अस्ति शीध्वं लुङ् लिट् येषां द्वन्द्वः नाम कथं विग्रहः वक्तव्यः शीध्वञ्च लुङ् च लिट् च शीध्वं लुङ्लिटः तेषां शीध्वं लुङ्लिटाम् इतरेतरयोगद्वन्द्वः अत्र भवति सम्यक् धः इति तृतीयं पदं वर्तते इति प्रथमान्तं वर्तते सम्यक् अकारः उच्चारणार्थकः अत्र वर्तते अङ्गात् इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति अङ्ग इति शब्दस्य प्रकृते अङ्ग इत्यस्य ग्रहणं कृतं वर्तते तस्य प्रयोजनम् अनुपदमग्रे स्फुटीभविष्यति सम्यक् अयं तु पदच्छेदः व्याख्याता अग्रे कथयति इणः इति अङ्गविशेषणं तदन्तविधिः नाम इण इति अङ्गम् इत्यस्य विशेषणं भवति अतः तदन्तविधिः भवति अतः इण् अथवा इण्णन्तस्य अङ्गस्य इति किमपि तत्र अर्थः लप्स्यते इण्णन्तात् इति लप्स्यते यतोहि पञ्चम्यन्तम् इत्युक्तं खलु अपदान्तस्य मूर्धन्यः इत्यधिकृतं नाम तस्य अधिकारो भवति तदाह
किमाह तद् अग्रिमे पाठे द्रक्ष्यामः। सूत्रार्थमाह तत् सूत्रार्थं वयम् अग्रिमे पाठे विचारयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिबन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे अयं 42 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।